ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच श्रीभगवानुवाच मय्यासक्तमनाः पार्थ मय्यासक्तमनाः पार्थ योगैर्युञ्जन्मदाश्रयः योगैर्युञ्जन्मदाश्रयः असंशयं समग्रं माय असंशयं समग्रं माय यथा ज्ञास्यसि तच्छृणु। यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः। इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यज् यज्ञात्वा नेह भूयोऽन्यज् ज्ञातव्यमवशिष्यते। ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये। कश्चिद्यतति सिद्धये। यततामपि सिद्धानां यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। खं मनो बुद्धिरेव च। अहङ्कार इतीयं मे अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्याम् अपरेयमितस्त्वन्याम् प्रकृतिं विद्धि मे पराम्। प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो जीवभूतां महाबाहो ययेदन्धार्यते जगत्। ययेदन्धार्यते जगत्। एतद्योनीनि भूतानि एतद्योनीनि भूतानि सर्वाणीत्युपधारय। सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। प्रभवः प्रलयस्तथा। मत्तः परतरन्नान्यत् मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय। किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतम् मयि सर्वमिदं प्रोतम् सूत्रे मणिगणा इव। सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु प्रणवः सर्ववेदेषु शब्दः खे पौरुषन्दृषु। शब्दः खे पौरुषन्दृषु। पुण्यो गन्धः पृथिव्यां च
पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् तेजस्तेजस्विनामहम् बलं बलवताय चाहं बलं बलवताय चाहम् कामरागविवर्जितम् कामरागविवर्जितम् धर्माविरुद्धो भूतेषु धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा ये चैव सात्विका भावा राजसास्तामसाश्च ये राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि मत्त एवेति तान् विद्धि न त्वहन्तेषु ते मयि न त्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैर् त्रिभिर्गुणमयैर्भावैर् एभिः सर्वमिदं जगत् एभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मोहितन्नाभिजानाति मामेभ्यः परमव्ययम् मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी दैवी ह्येषा गुणमयी मम माया दुरत्यया मम माया दुरत्यया मामेव ये प्रपद्यन्ते मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते मायामेतान्तरन्ति ते न मां दुष्कृतिनो मूढाः नमान् दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः प्रपद्यन्ते नराधमाः माययापहृतज्ञाना मायया परुतज्ञाना आसुरं भावमाश्रिताः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः अहं स च मम प्रियः उदाराः सर्व एवैते उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् ज्ञानी तात्मैव मे मतम्
आस्थितः स हि युक्तात्मा आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति वासुदेवः सर्वमिति समहात्मा सुदुर्लभः समहात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः प्रपद्यन्ते न्यदेवताः तन्तन्नियममास्थाय तन्तन्नियममास्थाय प्रकृत्या नियता स्वया प्रकृत्या नियता स्वया यो यो यान्तनुं भक्तः यो यो यान्तनुं भक्तः श्रद्धयार्चितुमिच्छति श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धान् तस्य तस्याचलां श्रद्धान् तामेव विदधाम्यहम् तामेव विदधाम्यहम् सतया श्रद्धया युक्तः सतया श्रद्धया तस्याराधनमीहते तस्याराधनमीहते लभते च ततः कामान् लभते च ततः कामान् मयैव विहितान् हितान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषाम् अन्तवत्तु फलं तेषाम् तद्भवत्यल्पमेधसाम् तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नम् अव्यक्तं व्यक्तिमापन्नम् मन्यन्ते मामबुद्धयः मन्यन्ते मामबुद्धयः परं भावमजानन्तो परं भावमजानन्तो ममाव्ययमनुत्तमम् ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य नाहं प्रकाशः सर्वस्य योगमाया समावृतः योगमाया समावृतः मूढोऽयन्नाभिजानाति मूढोऽयन्नाभिजानाति लोको मामजमव्ययम् लोको मामजमव्ययम् वेदाहं समतीतानि वेदाहं समतीतानि वर्तमानानि चार्जुन वर्तमानानि चार्जुन भविष्याणि च भूतानि भविष्याणि च भूतानि मां तु वेद न कश्चन मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहम् सर्वभूतानि सम्मोहम्
सर्गे यान्ति परन्तप सर्गे यान्ति परन्तप येषां त्वन्तगतं पापै येषां त्वन्तगतं पापै जनानां पुण्यकर्मणां जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय जरामरणमोक्षाय मामाश्रित्य यतन्ति ये मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं माम् साधिभूताधिदैवं मां साधियज्ञै च ये विदुः साधियज्ञै च ये विदुः प्रयाणकालेऽपि च मान् प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु ॐ श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः हरये नमः हरये नमः हरये नमः